श्रीमद्भगवद्गीதை अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगम्। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोषि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विषक्कर्मसंज्ञितः अधिभूतं क्षरो भाव पुरुषच्छादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्धकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामेवैषस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यकामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविन् पुराणमनुचासितारम् अनोरणीयां समनुस्मरेद्यः सर्वस्य ताधारमचिन्तरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश सम्यक् स तं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यदयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोकृति नृत्य च मूर्त्यन्यादयात्मनः प्राणम् आस्थितो योगतारणाम् उमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन्तेऽहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यचः।